आम्, अत्र किं किं तथा कर्तव्यं कृपया वदतु। हरि ओम्, श्रूयते वा ध्वनिः? श्रूयते श्रूयते। आम्। जनद्वयमेव अस्ति, परन्तु आरम्भं कुर्मः। यदि जनाः आगच्छन्ति चेत् प्रतीक्षामपि कर्तुं शक्नुमः। भवतु। तर्हि अत्र संस्कृत विकिपीडिया इति कश्चन जालस्थानः। एषः अर्थात् यत्किमपि अत्र कार्यं भवति एतस्मिन् जालस्थाने तत्र भाषाप्रियाः ये जनाः भवन्ति ते एव कार्यं कुर्वन्ति अत्र बहुधा। कथं चेत् ते इच्छन्ति यद् अस्माकं भाषायां यत्किमपि ज्ञानमस्ति वा अन्यत्र यत्किमपि ज्ञानमस्ति तत् सर्वं संस्कृतभाषया वा हिन्दीभाषया वा स्वभाषया या भाषा तस्मै प्रिया अस्ति तया भाषया तद् ज्ञानम् उपलब्धं भवेत्। अर्थात् संस्कृत विषयेषु संस्कृत भाषायां मूलतः यद् ज्ञानम् उपलब्धम् अस्ति तत् पुनः सर्वेभ्यः संस्कृतमाध्यमेन एव, परन्तु सरलसंस्कृतमाध्यमेन संस्कृत विकिपीडिया जालस्थाने उपलब्धं भवेत्। तदधिकं एतत् आङ्ग्लभाषायां हिन्दीभाषायां वा अन्यप्रादेशिकभाषासु यद् ज्ञानम् उपलब्धमस्ति तद् अपि सरलसंस्कृतमाध्यमेन संस्कृत विकिपीडिया जालस्थाने उपलब्धं भवेत् इति एतस्य जालस्थानस्य मुख्य उद्देश्यमस्ति। अपरम् अत्र उपरि यथा दृश्यते अधुना sa.m.wikipedia.org एतत् किमस्ति अधुना इतः दूरभाषे एव उपयोगं कर्तुं शक्नुमः, परन्तु वास्तव्येन दूरभाषे यत् किमपि दृश्यते ततः भिन्नतया डेस्क्टाप् मध्ये दृश्यते तथा तत्र लिखितं भवेत् sa.wikipedia.org। अत्र मोबाइल तत्र न भवति, अतः एम् निष्कासितं भवति। अग्रे चलामः चेत् संस्कृत विकिपीडिया जालस्थानस्य उद्देश्यं तु भवन्तः ज्ञातवन्तः, परन्तु एतस्य पृष्ठे संस्कृतभारती इति काचित् संस्था अपि कार्यं करोति। तत् संस्थायाः किमपि तत्र किम् आर्थिकं वा अन्य रीत्या किमपि कोऽपि सम्बन्धः नास्ति। वास्तव्येन संस्कृतभारती इति किं करोति चेत् संस्कृतभारती प्रेरयन्ति जनान् यत् ते अत्र आगत्य सरलसंस्कृतेन लेखान् लिखेयुः, स्वस्य पार्श्वे यत् किमपि ज्ञानमस्ति तस्य ज्ञानस्य अत्र एतस्य जालस्थानस्य माध्यमेन विस्तारं कुर्युः इति संस्कृतभारत्याः उद्देश्यमस्ति। अपरम् संस्कृतभारत्याः गुजरात् प्रदेशे पाणिनीयम् इति अस्ति। तत्र पाणिनीये तत्र संस्कृत विकिपीडिया कार्यालयः अस्ति। इतः सर्वं कार्यं प्रचलति। संस्कृत विकिपीडिया सम्बद्धं यत् किमपि कार्यं भवति तत्। अधुना इतोपि अग्रे गच्छामः। अधुना भवन्तः ज्ञातवन्तः विकिपीडियायाः उद्देश्य संस्कृतभारत्याः उद्देश्य एवम् आसीत् यत् जनाः सम्पादनं कुर्युः, परन्तु कथं चेत् यथा संस्कृतभाषायाः सम्भाषणं जनाः कुर्वन्ति, जनान्दोलनम् अभवत् संस्कृतसम्भाषणम् इति, तथैव संस्कृत विकिपीडिया अपि जनान्दोलनं भवेत्। तेन किमस्ति, बहवः जनाः तत्र युक्ताः भवेयुः, तत्र स्वविचारान् प्रस्थापयेयुः इत्यादिकं संस्कृत भारत्याः उद्देश्यमस्ति। केवलं संस्कृत विकिपीडिया सम्बद्ध यः कोऽपि प्रकल्पः चलति तस्मिन् सन्दर्भे। अग्रे चलामः। संस्कृत विकिपीडिया मुखपृष्ठं यथा भवता पूर्वं दृष्टं, एवं
संस्कृत विकिपीडिया जालस्थाने अधुना कति लेखाः सन्ति इति दृश्यते खलु। 11,000 चतुर्त्रिंशत् अधिक 700 लेखाः तत्र सन्ति। अग्रे किञ्चित् अधः नयतु। अधः यदि स्वशिक्षा इति नुदतु, विकि स्वशिक्षा उपरि अस्ति गतम्, वर्णमाला लिखितमस्ति तस्य अधः। अधुना कोऽपि यदि आरम्भे अत्र आगच्छति चेत् एवं मुखपृष्ठात् अत्र आगन्तव्यं भवति, तत्र अत्र सर्वं लिखितमस्ति किं विकिपीडिया इति चेत् बहूनां सहयोगेन एषः किं विश्वकोशः प्रचलति। एवं सर्वे अत्र स्वस्य योगदानं कर्तुं प्रभवन्ति। पश्चात् सम्पादनं मध्ये गच्छतु। सम्पादने एवम् अस्ति यत् कथम् अत्र सम्पादनं भवेत् इति अस्माभिः द्रष्टव्यं भवति चेत् सम्पादनं यदि कोऽपि कर्तुम् इच्छति चेत् तत्र कथं भवति इत्यादिकं सर्वम् अत्र लिखितमस्ति। पश्चात् अग्रे गच्छतु। एतत् सर्वम् अहं पश्चात् बोधयामि। केवलम् अधुना किं कुर्मः, केवलं प्रयासं कुर्मः। विन्यासः इत्यत्र गच्छतु। अधुना एवं प्रयासं कुर्मः यत् यदि कुत्रचित् लिखितमस्ति एतस्मिन् सन्दर्भे चेत् कथं वयं ततः मार्गदर्शनं प्राप्तुं शक्नुमः इति प्रप्रथमं पश्यामः वयम्। अधुना विकिपीडिया जालस्थाने कथम् अत्र कार्यं प्रचलति, कथम् अस्य उपयोगः करणीयः भवति, अधः नयतु किञ्चित्। अधुना चिन्तयतु, वर्ड मध्ये यथा वयं कुर्मः तथा कथं भवति, टैग कथम् अस्ति, पश्चात् तथा कथं प्रचलति अत्र, तत्सर्वम् अत्र प्रदर्श्यते। अर्थात् कथं तत्र कार्यं प्रचलति, कथं करणीयम् इत्यादिकं सर्वम् अत्र लिखितमस्ति। उपरि गच्छतु, अपरे प्लवने गच्छतु। विकिपीडिया सम्पर्कः इति एतस्य आवश्यकता नास्ति, उल्लेखः इत्यस्यापि अधुना चिन्ता नास्ति। अधुना अग्रे नयतु। विकिपीडिया सम्पर्कः पश्चात् सम्भाषणपृष्ठम् अवधेयं पञ्जीकरणम् इत्यत्र नयतु। पश्चात् अवधेयम् उपरि गच्छामः। अधुना सदस्यता प्राप्ति कथं भवति। अधुना किमस्ति अत्र संस्कृतजनाः बहुधा किं कुर्वन्ति, एवमेव संस्कृत विकिपीडिया जालस्थानं प्रति गच्छन्ति। पश्चात् ते तत्र यदि किमपि परिष्कारं कर्तुम् इच्छन्ति वा किमपि लेखितुम् इच्छन्ति चेत् किं ते तत्र गच्छन्ति, एवमेव प्रवेशम् अकृत्वा ते सम्पादनं कुर्वन्ति। परन्तु वास्तव्येन यदि वयम् इच्छामः यत् योग्यतया सम्पादनं भवेत्, पश्चात् अस्माकं यत् कार्यमस्ति तद् अस्माकं लेखायां किं चिह्नितं भवेत्, तस्य गणना भवेत् अस्माकं लेखायां चेत् अस्माभिः प्रवेशः करणीयः भवति। तेन एव किं भवति, अत्र विकिपीडिया मध्ये भवता कथं कार्यं कृतम् इति, किं कार्यं कृतं, कथं कार्यं कृतं, कीदृशं कार्यं कृतं, बहुधा किं भवति, कोऽपि आगत्य नाशात्मकं कार्यमपि करोति चेत् यथा सः आगच्छति, यदि सः सदस्यतां प्राप्तवान् स्यात् चेत् वयं तेन सह सम्भाषणं कृत्वा वक्तुं शक्नुमः यत् भोः एवं कार्यं मा करोतु इति। तदा पञ्जीकरणं कृतं भवति चेत् वयं परस्परं संवादं कर्तुं शक्नुमः, यथा अग्रे प्रदर्शितम् आसीत्। परन्तु अधुना संवादे मुख्यतया एवं भवति, तत्र एकं सन्देशं स्थापयामः, अपरः यदा पश्यति तदा तस्य सन्देशस्य प्रत्युत्तरं ददाति इति। अधुना किञ्चित् अधः नयतु। पञ्जीकरणं कथम् इति चेत् अत्र सर्वं लिखितमस्ति, परन्तु पञ्जीकरणाय तत्र एकमस्ति प्रविश्यताम् इति, साक्षात् उपरि अस्ति। कदाचित् अत्र अस्ति, अत्र तद् किमुच्यते, विकिपीडिया लिखितमस्ति, तस्य पार्श्वे यद् रेखात्रयमस्ति तत्र नुदतु। तत्र प्रविश्यताम् इति यत् अधुना मा नुदतु, परन्तु चिन्ता नास्ति, प्रविश्यताम् इति नुदितम् अस्ति भवतु। तर्हि अत्र लेखा, अत्र यदा अस्माकं फेस्बुक् मध्ये वा अन्यत्र यूजर् ऐडी भवति, तथा अत्र अस्माभिः किं करणीयम्, अत्र अस्माकं यूजर् ऐडी स्थापनीयम्।
परन्तु अधुना एतत् केषां कृते अस्ति चेत् ये अधुना पूर्वस्मादेव अत्र सदस्यतां प्राप्तवन्तः तेभ्यः एव एषा गवेषिका अस्ति। अधुना येन नूतनतया प्रवेशः करणीयः अस्ति चेत् अधः लिखितम् अस्ति विकिपीडिया सह योजनम् इति, तत्र नुदतु अधुना। अधुना तदा अत्र सदस्यता प्राप्यताम् इति पृष्ठमागतम्। अधुना कथं चेत् स्वस्य सदस्यनाम अत्र लेखनीयं भवति। उपरि कूटशब्दवारद्वयं लिखतु, पश्चात् ईमेल आईडी विपत्रसङ्केतं निश्चयेन लिखन्तु। किमर्थं चेत् यदि कूटशब्दविस्मरणं भवति चेत् इतः एव प्राप्तुं शक्नुमः। अन्यथा किं भवति, पुनः नवीनां लेखां रचयामः इति स्थितिः उद्भवति। अतः किं करणीयं भवति, नवीना लेखा न रचनीया भवेत्। अतः अस्माभिः विपत्रसङ्केतः प्रदातव्यः भवति। पश्चात् अधः कैप्चा इति कृत्वा कोऽपि अत्र सदस्यतां प्राप्तुं शक्नोति। अधुना एकं वयं प्रैक्टिकल कुर्मः। पूर्वं सदस्यता कथं प्राप्यते चेत् भवन्तः सर्वे यदा यस्य कोऽपि सदस्यता नास्ति सः अनेन माध्यमेन एकवारं सदस्यतां प्राप्तुं प्रयत्नं कुर्यात्। यस्य नास्ति, यदि सर्वेषाम् अस्ति चेत् वयम् अग्रे चलामः। कृपया सूचयतु। हरि ओम्। अग्रे चलामः। भवतु। तर्हि यदि सदस्यता इतः प्राप्यते चेत् उपरि एकवारं गच्छतु, तत्र मुखपृष्ठं प्रति साक्षात्। एवमस्ति, अत्र सर्वं मया संस्कृते कृतम् आसीत्। यथा अत्र घर इत्यादिकं सर्वं हिंदी भाषायां वा अन्यत्र यथा दृश्यते। परन्तु किमस्ति, अत्र यत् इंटरफेस अस्ति तत्र सर्वदा परिवर्तनं स्वतः भवति। अत्र ते किमपि अद्यतनं अपडेट इति कुर्वन्ति एव। चेत् अद्यतनं भवति चेत् किमस्ति, यत् किमपि पुरातनः अवकरः अस्ति सः आगच्छति। अतः कृपया एतत् इत्यस्य अवगणनां कुर्वन्तु। पश्चात् वयं कुर्मः तस्य कथं अनुवादं भवति इत्यादिकं वयं अग्रे पठामः। अग्रे चलामः चेत् अत्र अधः गच्छतु चेत् अधः किञ्चित् नयतु। अधुना अत्र कीदृशाः लेखाः सन्ति चेत् शास्त्रीयलेखाः, अर्थात् किमस्ति, अस्माकं शास्त्रसम्बद्धं यदा कालिदास अस्ति वा दर्शनम् अस्ति वा अन्यत् किमपि चेत् वयं किं कुर्मः, यदि कोऽपि संस्कृत विकिपीडिया जालस्थानं प्रति आगच्छति चेत् कथं कार्यम् अर्थात् कथं कार्यम् अत्र चलति, अर्थात् कीदृशाः लेखाः अत्र सन्ति इति ते द्रष्टुं शक्नुवन्ति। अतः वयम् अत्र शास्त्रीयान् लेखान् प्रदर्शयामः चेत् प्रतिदिनम् अत्र किञ्चित् परिवर्तनं भवति। अधुना दक्षिणतः नयतु, तत्र आधुनिकलेखाः अपि सन्ति चेत् तत्र कथम्, अधुना तु अत्र ब्रह्मगुप्तः इत्यस्य परिचयः स्थापितः अस्ति। एवं तु अत्र एषः विषयः शास्त्रीयः एव वक्तुं शक्यते, परन्तु अत्र यत् लिखितम् अस्ति तत् आधुनिक किं पद्धत्या सर्वं लिखितम् अस्ति, अर्थात् सरलसंस्कृतमाध्यमेन। पश्चात् जीवनं तस्य कथम् आसीत्, तस्य कृतीनां परिचयः इत्यादिकम्, अर्थात् परिचयात्मकः कश्चन लेखः अस्ति चेत् एषः अधुना आधुनिकलेखे दरीदृश्यते।
तदा तादृशमेव बहुधा किमपि अस्ति, यथा स्टेच्यू ऑफ यूनिटी अर्थात एकता मुक्ति मूर्तिः, पश्चात् बहु ये दर्शनीयानि स्थानानि सन्ति, पश्चात् यत्किमपि आधुनिकया आगच्छति, यथा GST इत्यादिकं सर्वम् अत्र वयं प्रदर्शयामः। तेन किमस्ति, आधुनिकलेखान् अपि वयं यथा अन्यभाषायां कोऽपि किं ज्ञानविषयः अस्ति, तं विषयमपि वयं संस्कृतमाध्यमेन अनुवादं कृत्वा स्थापयितुं शक्नुमः। यथा चिन्तयतु, कश्चन क्रिकेट् खेलस्य प्रेमी अस्ति चेत् सः किं कर्तुं शक्नोति, अत्र यदा कोऽपि तस्य प्रिय क्रीडालुः अस्ति, तस्य सः किं एकं सम्यक् लेखं निर्मातुं शक्नोति वा, तस्य यः लेखः अस्ति तत्र अद्यतनीकरणमपि कर्तुं शक्नोति। यथा एकवारं सः तत्र लिखितमस्ति अनेन 500 कृतमस्ति चेत् द्वितीयवारं सः पुनः 100 करोति चेत् 6 वारं तेन 100 कृतम् इति सः अद्यतनं कर्तुं शक्नोति। तादृशम् अत्र भवति। अधुना किञ्चित् एतस्य अधः नयतु चेत् श्लोकः आगच्छति। अधुना सुभाषितश्लोकाः अत्र स्थापिताः सन्ति, येन अस्माकं संस्कृतभाषायां ये केऽपि श्लोकाः सन्ति तेषामपि सर्वेभ्यः प्रदर्शनं भवेत्। परन्तु अत्र एका समस्या अस्ति यत् एते श्लोकाः अति न्यूनाः अस्माकं पार्श्वे सन्ति, 30 श्लोकाः एव सन्ति। परन्तु अस्माकं चिन्तनमस्ति यत् वयम् अग्रे अत्र 100 वा प्रतिदिनस्य एकम्, अर्थात् प्रतिदिनस्य एकं कृत्वा तत्र 65 वयं कर्तुम् इच्छामः। तेन किमस्ति, वर्षे एकवारमेव तत्र श्लोकः प्रदर्शितः भवेत्। कारणम् अत्र ऑडियो आवश्यकं भवति, अतः पूर्वम् अस्माकं पार्श्वे एवं न आसीत् यद् वयं शुद्धतया ऑडियो निर्माणं कर्तुं शक्नुमः। परन्तु अधुना किञ्चित् अस्ति सर्वेषां पार्श्वे, किं फिल्टर् इत्यादिकमपि आगतम् अस्ति चेत् कोऽपि तथा साहाय्यमपि कर्तुम् इच्छति चेत्, यथा बहु सम्यक् श्लोकः अस्ति चेत् ते श्लोक रेकॉर्डिंग कृत्वा संस्कृतमाध्यमेन तस्य किम् अर्थघटनं कृत्वा तद् अत्र प्रेषयितुं शक्नोति। वयं तत्र अपलोड अपि कुर्मः तस्य एव लेखामाध्यमेन, न तु मम, न तस्य लेखामाध्यमेन एव उपारोपयिष्यामः। पश्चात् अत्र प्रदर्शितमपि भविष्यति। तस्य वामतः नयामः चेत् तत्र किं ज्ञायते भवता इति विभागः अस्ति। अत्र वयं किं कुर्मः, यथा गीतायाः 12 अध्याय किम् 18 अध्यायेषु कथं कानि कानि नामानि इत्यादिकं सर्वम् अस्ति। पश्चात् किमपि यथा प्रश्नाः भवन्ति खलु, कति वेदाः सन्ति, वेदाङ्गानि 6 कानि सन्ति इत्यादिकं वयं प्रश्नात्मकम् अत्र विभागं स्थापयामः तेन। परन्तु अत्रापि बहु किमपि नास्ति, यतः किं जनानां एवं तु अहम् एकाकी एव कर्तुं शक्नोमि, परन्तु यदि जनानाम् अत्र किं सम्मिलितः प्रयासः भवति चेत् कर्तुम् अधिकं सौकर्यं भवति। अन्यथा किमस्ति, अहं मम मनसि यत् किमपि आगच्छति अहं तत् करोमि इति योग्यं न भवति। अतः ज्ञायते किं भवता इत्यस्मिन् अपि भवन्तः यदि कमपि प्रश्नं प्रेषयितुम् इच्छन्ति चेत् अहं स्वीकारं कृत्वा अत्र प्रदर्शयितुं प्रयासं करिष्यामि। अधुना भवद्भिः सर्वं दृष्टं यत् आरम्भतः उपरि यत् संस्कृत विकिपीडिया इति जालस्थानस्य शीर्षभागः अस्ति, ततः आरभ्य अधः पर्यन्तम्। अधुना एकम् अहं निवेदनं करोमि, अत्र यद् रक्तवर्णीयम् एकम् अत्र एरो दृश्यते उपरि 16 लिखितं 16 लिखितमस्ति, तस्य पार्श्वे टैब मध्ये तत्र अधः डेस्कटॉप साइट इति करोतु। अधुना एतत् सर्वं सम्यक्तया द्रष्टुं शक्यते। पश्यतु, अधुना एतस्य अधः किञ्चित् नयामः चेत् अधुना किञ्चित् जूम करोति वा यथा किमपि करोति चेत् अधः विकिस्रोतः इति। अधुना
एकवारं किञ्चित् उपरि नयतु, एवमेव जूम् कृत्वा एव उपरि नयतु। हा, एतत् किमस्ति, संस्कृत विकिपीडिया इति अस्ति। विकिपीडिया इत्युक्ते अत्र किं भवति, संस्कृत विषयाः एव भवन्ति, अर्थात् चिन्तयतु वेद विषयः अस्ति, वेद इत्यस्य लेखः अस्ति चेत् तस्य वेदे कथं किमस्ति, के विषयाः सन्ति, तस्य प्राचीनता, तस्य विषये यत्किमपि संशोधनं जातम् इत्यादिकम् अत्र भवति। अर्थात् परिचयात्मकलेखाः, परिचयात्मकं विषयाः अत्र भवन्ति। अधः नयतु। परन्तु यदि वेदे किं लिखितमस्ति, वेदाः सम्पूर्ण वेदग्रन्थः एव आवश्यकः चेत् अत्र विकिस्रोतः इत्यस्मिन् नवीन टैब् मध्ये उद्घाटयतु। हा, चिन्ता नास्ति। अधुना पश्यतु चेत् संस्कृत स्रोतः इत्युक्ते भवन्तः सर्वे जानन्ति, यत्र मूलभूतग्रन्थाः एव भवन्ति चेत् अधुना अत्र मुख्यग्रन्थाः अपि सन्ति, पश्चात् श्रव्य साहित्यमपि अस्ति, वर्गसर्वस्वम् इत्यादिकं सर्वम् अत्र द्रष्टुं शक्यते। अधुना यदि भवन्तः पश्यन्ति चेत् उपरि, हा, अत्र बहवः लेखाः तु सन्ति एव। लेखाः इत्युक्ते अधुना अत्र एतानि पृष्ठानि सन्ति इति प्रदर्शयति। अधुना उपरि कोऽपि भवान् अन्वेषणं करोतु चेत् लिखतु अभिज्ञान शाकुन्तलम् इति। अत्र हा न तत्र चिन्ता नास्ति, एतदपि अहं वदामि, पश्चात् नयतु अग्रे। यदि कोऽपि टङ्कणं न जानाति, संस्कृत लेखितुं न जानाति सङ्गणके, चेत् अधः गच्छतु। अत्र तु एतत् सर्वं प्रदर्शितमस्ति, साहाय्य देवनागरी लिप्यां कथं लेखनीयम् इति अत्र प्रदर्शितमस्ति। अन्ते एकं चित्रमपि दत्तमस्ति, यदि कोऽपि इन्स्क्रिप्ट् मध्ये कर्तुम् इच्छति चेत् इतः कर्तुं शक्नोति। अधुना उपरि गच्छतु। अर्थात् लेखनसाहाय्यं यद् लिखितमस्ति तत्र यदि कोऽपि इच्छति यद् अहं विस्मरामि यदत्र कः अक्षरः कुत्र आगच्छति चेत् तत्र कर्तुं शक्नोति। अधुना उपरि एका पेटिका दृश्यते, तत्र अन्विष्यताम् इति लिखितमस्ति उपरि। हा, विकिपीडिया अन्विष्यताम् इति। तत्र अभिज्ञानशाकुन्तलं वा अन्यं, हा, नागतं, स्पेस् मा ददातु, रिक्तस्थानं मास्तु मध्ये, अन्यथा न आगच्छति। हा, अधुना एंटर ददातु। विकिपीडिया मध्ये गतम्। अत्र उपरि यद् विकिपीडिया इति लिखितमस्ति खलु, चिह्नं वामतः शीर्षभागे तत्र नुदतु। हा, विकिपीडिया चित्रमस्ति, तत्र एव नुदतु। पृष्ठे एकवारं बैक्। हा, विकिपीडिया, हा, स्वतंत्र विश्वकोश इति लिखितं। हा, अधुना ततः अधोभागे विकिस्रोतः इति अस्ति, तत्र नुदतु। हा, अधुना अत्र अन्वेष्यताम् इत्यत्र, हा, विकिस्रोतः अन्विष्यताम्, अभिज्ञानशाकुन्तलम्। हा, नुदतु। अधुना चिन्तयतु, बहवः जनाः सन्ति, ये कोऽपि वेदान्तं पठति, कोऽपि अस्ति यः साहित्यं पठति, कोऽपि व्याकरणं पठति, वा कोऽपि वेदं पठति, यत्किमपि पठति तत् सर्वम् अत्र ग्रन्थाः अत्र तेषां सर्वेषां विषयाणाम् अत्र स्थापिताः सन्ति। यदि कोऽपि विषयः नास्ति, अर्थात् चिन्तयतु, केवलम् अधुना अत्र तु अस्ति, परन्तु केवलं वदामि, चिन्तयतु अत्र काव्यप्रकाशः नास्ति चेत् भवन्तः वक्तुं तत्र स्कैन् कृत्वा अत्र स्थापयितुं शक्नोति। द्वितीयं,
यदि नास्ति चेत् तत्र मुखपृष्ठं मुखपृष्ठस्य पार्श्वे एका सभा इति अस्ति चेत् तत्र गत्वापि वक्तुं शक्नोति यत् एषः ग्रन्थः अत्र नास्ति, यदि कोऽपि साहाय्यं कर्तुम् इच्छति चेत् सः करिष्यति। यत् अर्थात् भवते कोऽपि लेखा वा सोरि कोऽपि ग्रन्थः आवश्यकः चेत् यदि उपलब्धः अस्ति चेत् कोऽपि साहाय्यं करिष्यति, एवमस्ति। अधुना किञ्चित् अत्र ज़ूम् कुर्मः चेत् ज्ञायते अभिज्ञानशाकुन्तलस्य सर्वम् अत्र दत्तमस्ति। पश्यतु, प्रथमाङ्क द्वितीयाङ्क एवं सर्वम् अत्र अन्तिम अङ्क पर्यन्तं सप्त अङ्काः सन्ति, तत्र सर्वं लिखितमस्ति। अधुना कोऽपि यदि कोऽपि जानाति चेत् अत्र अन्वेषणमध्ये उपरि लिखितमस्ति खलु, अन्वेषणं पेटिका अस्ति, हाँ शोधः, अभिज्ञानशाकुन्तलं शोधः, तत्र किमपि लिखतु यत् अभिज्ञानशाकुन्तले अस्ति तथा। भवन्तः जानन्ति एव आरम्भे, हाँ स्थापयतु, एंटर। पश्यतु, आगतं। तृतीय अंके अस्ति लब्धं नेत्रनिर्वाणम् इति चेत् यदि वयं संशोधनमपि कुर्मः, बहवः जनाः संशोधनमपि कुर्वन्ति वा किमपि पठितुम् इच्छन्ति चेत् अत्र अन्वेषणं कृत्वा लेखे सोरि ग्रन्थे कुत्र किम् अस्ति इत्यपि द्रष्टुं शक्नुवन्ति। अधुना चिन्तयतु, अधुना कोऽपि संशोधनं कुर्वन् अस्ति, तत्र गुरुशब्द इति अर्थात् गुरुविषये कुत्र कुत्र अमुकग्रन्थे आगच्छति इति सः द्रष्टुमिच्छति चेत् कथं चेत् सः एवमेव तस्य ग्रन्थस्य अन्वेषणे गत्वा गुरु इति लिखति चेत् आगच्छति वा प्रथमे अध्याये अस्ति, षष्ठे अध्याये अस्ति, द्वादशे अध्याये अस्ति, एवं कुत्रचित् आगच्छति। पश्चात् सः तस्य आधारेण गुरुविषये स्वस्य अन्वेषणं कर्तुं शक्नोति। अतः एतस्य उपयोगः तथा तस्य कृते अपि भवितुम् अर्हति। अधुना विकिस्रोत इति अहं चिन्तयामि सर्वे ज्ञातवन्तः। एकवारं विकिस्रोत इत्यस्य यत् चिह्नम् अस्ति तस्मिन् एकवारं नुदतु। हाँ, किञ्चित् अधः नयतु। अधुना मध्ये विकि सूक्तिः इति लिखितमस्ति, विकि सूक्तिः इति। हाँ, अधुना अत्र किम् आसीत्, विकि स्रोत आसीत् essay.wikisrote.org। अधुना किम् अस्ति, essay.wikicode.org। अधुना अत्र किम् अस्ति, यथा अधुना महोदयेन अन्वेषणं कृतमासीत् नेत्रनिर्वाणम् इत्यस्य चेत् अधुना तादृशं सः अत्रापि अन्वेषणं करोति। यदि अत्र किमस्ति, अत्र किञ्चित् अल्पम् अस्ति, कारणम् अत्र तु बहु अस्माकं कृते आवश्यकता न आसीत् यद् वयं सूक्तीनां भिन्नतया किं निर्माणं कृत्वा अर्थात् अन्वेषणं कृत्वा अत्र लेख निर्माणं कुर्मः इति। अतः अत्र किञ्चित् न्यूनं प्राप्यते। परन्तु यदि कोऽपि प्रसिद्ध यथा कोऽपि प्रसिद्ध किमपि वाक्यमस्ति, किमपि प्रसिद्धं वाक्यमस्ति चेत् अत्र द्रष्टुं शक्यते। अधुना अत्रापि अन्वेष्यताम् इत्यत्र गत्वा किमपि सामान्यं यथा प्रसिद्धम् अस्ति तस्य अन्वेषणं करोतु, यथा ब्रह्मसत्यं वा किमपि अन्यत् यत् मनसि आगच्छति तत् करोतु, चिन्ता नास्ति। यदि भविष्यति चेत् आगच्छति, अन्यथा प्रदर्शयति नास्ति इति। न नास्ति चेत् एतद् अत्र किमस्ति, यदि एषा सूक्तिः अत्र अभविष्यत् चेत् तत्र सर्वं पृष्ठात्मकं सर्वं प्रदर्शयित्वा सा सूक्तिः कुत्र अस्ति, कथं तस्य कः अर्थः, कथं तस्य काण्टेक्स्ट् भवति इत्यादिकं सर्वम् अत्र प्रदर्शयति। अधुना कुत्रपि एतेषु कुत्रचित् नुदतु, चिन्ता नास्ति। अहं निजः परो वेति इति नुदतु एकवारं, चेत् अस्माकं ज्ञानं भवति यत् कथम् एतत् कार्यं करोति इति। प्रप्रथमे अस्ति अयं निजः परो वेति गणना बहुचेतसा लघुचेतसां
उदारचरितानां तु एवं प्रदर्शयति। पश्यतु चेत् वयं किं कर्तुं शक्नुमः, अत्र यदि एष क्षम्यताम् अस्मि। हरि ओम्। हाँ, तर्हि अत्र कथं भवितुमर्हति चेत्, या कापि सूक्तिः अस्ति तस्य अन्यभाषासु अनुवादः अपि प्राप्यते। पश्चात् अन्यत् किमपि तत्सम्बद्धम् अस्ति। अधुना अत्र तु अत्र लिखितमस्ति हितोपदेशग्रन्थ इति, परन्तु तत्र सर्वं यत्किमपि काण्टेक्स्ट इत्यादिकं सर्वम् अस्ति तत् सर्वं प्राप्यते अत्र, अतः चिन्ता न भवति। अधुना किञ्चित् तस्य विकिसूक्तयः इति लिखितमस्ति, तत्र चिह्ने एकवारं नुदतु, यदा वयम् अग्रे गच्छामः। अधुना मध्ये विकी शब्दकोशः इति अस्ति दक्षिणतः। अधुना एतस्य उपयोगः यदा शब्दकोशत्वेन भवन्तः कर्तुं प्रभवन्ति, एतस्य उद्देश्यम् अतीव सामान्यमस्ति। यत् भवन्तः जानन्ति यत् संस्कृतक्षेत्रे यः कोऽपि शब्दः अस्ति, तस्य शब्दस्य आङ्ग्लभाषायां वा हिन्दीभाषायाम्, एवं तु आङ्ग्लभाषायां संस्कृतभाषायां कः अर्थः, कीदृश तस्य उपयोगः भवति इत्यादिकं सर्वं यद् द्रष्टुम् इच्छन्ति चेत् अत्र प्राप्यते। चिन्तयतु, अत्र लिखतु उपरि अन्विष्यतां मध्ये सङ्गणकमिति। कंप्यूटर लिखितमस्ति खलु, पश्यतु। यदि सङ्गणक विषये लेखन अर्थात् पृष्ठं निर्मितमपि नास्ति, तथापि कंप्यूटर यदि सङ्गणकं कुत्रचिदपि आगच्छति शब्दकोशे चेत् तस्य अत्र प्रदर्शनं भवति। अधुना कंप्यूटर उपरि नुदति चेत् तस्य सर्वं ज्ञानं तत् सम्बद्धं यत् किमपि अस्ति सन्दर्भं तत् प्रदर्शयति। पश्यतु, उपरितः अधः नयतु, एवं सम्यक् ओके सम्पूर्णं प्रदर्शयति न खलु, चिन्ता नास्ति। चेत् कथमस्ति पश्यतु, कथं प्रदर्शयति इत्यादिकम्। अधुना कोऽपि तादृशं शब्दं कमपि तादृशं शब्दं स्वीकुर्मः। निषेध इति शब्दं लिखतु, निषेध इति। आगच्छति, चिन्ता नास्ति। एंटर कृतं वा? एवं। अधुना पश्यतु कथं प्रदर्शितं। कल्पद्रुम मध्ये कथमस्ति, पश्चात् वाचस्पत्यं मध्ये कथमस्ति, अतः आप्टे अपि प्रदर्शयते, पश्चात् मोन्युलर् विलियम्स् अस्ति चेदपि प्रदर्श्यते। पश्यतु, अतः आगच्छति, कदाचित् आगच्छति। शब्द सागरः आप्टे अस्ति। अधुना मोन्युलर् विलियम्स्, पछी वैदिक रिचुअल हिंदी। पश्यतु, सर्वत्र यदि एषः शब्दः कुत्रापि कुत्र अस्ति तत् सर्वमत्र प्रदर्शयते। अर्थात् भवता शब्दकोश स्वस्य पार्श्वे स्थापनीयः अपि न भवति। बहुधा किं कुर्वन्ति जनाः, शब्दकोश इत्यस्य कश्चन ऐप् निर्माणं कृतवान् अस्ति, अनुप्रयोगं चेत् तस्य अनुप्रयोगस्य उपयोगं कुर्वन्ति, परन्तु तत्र किं भवति, तत्र सीमितं भवति प्रप्रथमं। द्वितीयम्, अस्माकं दूरभाषे अपि तस्य किं स्थानं किञ्चित् तत् स्वीकरोति, परन्तु अत्र किमस्ति, अस्माभिः एवं प्रस्थाप्य अत्र यदा कदापि आवश्यकता भवति शब्दान्वेषणस्य चेत् वयम् अत्र अन्वेषणं कृत्वा वयम् एकस्मिन् पृष्ठे एव सर्वं द्रष्टुं शक्नुमः। वास्तविकता अस्ति। अनेन अस्माकं समयः रक्षितः भवति, पश्चात् एकत्र एव सर्वं प्राप्यते। अर्थात् एतत्तु अहं चिन्तयामि विकिपीडिया जालस्थानादपि अधिक उपयोगः एतस्य भवेत्। यदि कारणम् अस्माकं शब्दज्ञानम् आवश्यकं भवति, शब्दस्य विषये अस्माकं बहुधा चिन्तनीयमपि भवति। अतः सर्वे एतस्य अपि उपयोगं कुर्वन्तु इति मम किं परामर्शः अस्ति।
अत्र बहु अहं चिन्तयामि तावत्पर्यन्तम् आप्टे सम्पूर्णः यः शब्दकोशः अस्ति, मोनियर् विलियम्स् अस्ति, कल्पद्रुमः अस्ति, शब्दशः सागरः अस्ति, वः अन्येपि केचन आधुनिक शब्दकोशाः सन्ति, ते सर्वे अत्र प्रस्थापिताः सन्ति चेत् भवन्तः सर्वे तस्य उपयोगमपि कर्तुं शक्नुवन्ति। महोदय, भवान् स्वस्य मनसि यः कोऽपि संस्कृतशब्दः आगच्छति तस्य अन्वेषणं करोतु एकवारं। भवतः मनसि यः आगच्छति महोदय, सः शब्दः अतीव किमुच्यते सरलः अस्ति, किञ्चित् अन्यं संस्कृत आधुनिक किमुच्यते पारम्परिकं शब्दं स्वीकरोतु। यदा कठिनः भवति तादृशशब्दः, यदा कस्यापि ज्ञानं न भवेत् वा तथा किमपि। तु वर्ब अस्ति खलु, वर्ब अर्थात् धातु अस्ति। अधुना एकं करोतु, नाभेय इति शब्दम् अन्विषतु। नाभेय, नुदतु। एवं तु एतस्य विवरणं न्यूनं प्राप्यते कदाचित्, परन्तु पश्यतु एतस्य काठिन्यमस्ति, शब्दे काठिन्यमस्ति। कारणम् एषः शब्दः अहं चिन्तयामि तावत्पर्यन्तं बहवः न जानन्ति। कारणम् एषः शब्दः जैनेषु प्रचलितः अस्ति, न तु संस्कृते सामान्य संस्कृतभाषायां। परन्तु नाभेयः इत्यस्य कः अर्थः चेत् तत्र प्रदर्शितं। पश्यतु, तत्र नाभेयः अधः यः अस्ति नीलवर्णीयं, तत्र नुदतु एकवारं। तेन पृष्ठमपि द्रष्टुं शक्नुवन्ति जनाः। न तत्र न, अधः। भवतु, पश्यतु, चिन्तनास्ति, उभयत्र तत्रैव गच्छति। तदा नाभेः। अधुना पश्यतु कथं दृश्यते इति। चेत् कठिनतमः शब्दः अस्ति चेदपि वयम् अत्र तस्य उपयोगं कर्तुं शक्नुमः। अधुना अहं केवलं एकं निमेषमेव ददामि। भवन्तः सर्वे एकवारं संस्कृत विक्शनरी.org इत्यत्र गत्वा एकवारं स्वस्य मनसि यः शब्दः आगच्छति तस्य अन्वेषणं कुर्वन्तु इति निवेदनम्। महोदय, भवान् अपि करोतु कमपि शब्दम्। भवतु, अहं चिन्तयामि तावत्पर्यन्तं सर्वैः एकवारं तु अन्वेषणं कृतं स्यात्। पश्चात् यदि कठिनः शब्दः स्यादपि अर्थात् किम् अत्र रूपाणि न सन्ति, अर्थात् चिन्तयतु रामस्य इति कृतं चेत् न प्राप्यते, परन्तु राम इति कृतं चेत् प्राप्यते। एवमस्ति चेत् अस्माभिः किमस्ति, मूलशब्दस्य अन्वेषणं करणीयं। यथा वयं शब्दकोशे कुर्मः तथैव अत्र करणीयम्। अधुना चिन्तयतु वदतु। एकः शब्दः अत्र अस्ति, पाथेयम्। अत्र नो रिजल्ट्स् फौण्ड् इति दृश्यते। पाथेय इति पाथेय इति टङ्कितवान्, परञ्च तत्र किमपि न दृश्यते। एकनिमिषम्। अस्ति महोदय, पाथेय शब्दः अस्ति। एकवारं पुनः अन्वेषणं करोतु। बहु किमपि लिखितमस्ति। महोदय, भवान् एव करोतु। आगतम्। कदाचित् टङ्कणे कदाचित् इतस्ततः जातं स्यात्, अन्यथा तु सर्वं प्राप्यते एव। संस्कृतेन टङ्कनं करणीयं किल? महोदय, अधुना चिन्तयतु, पाथेय शब्दः कदाचित् कुत्रापि अस्ति चेदपि अन्वेषणं करणीयं चेत् अत्र तथैव करणीयं देवनागरी लिप्या। यदि अत्र पाथेयम् इति कारणं पाथेय पुनश्च नो रिजल्ट् इति दृश्यते। भवतु, पुनः एकवारम् अनन्तरं करिष्यामि। एषः महोदय अधुना तत्र प्रदर्शयति, पश्यतु।
चेत् आगच्छति। हाँ, कदाचित् कुत्रचित् अन्य समस्या स्यात्, परन्तु आगच्छति। अधुना विकि शब्दकोशः इति यः चिह्ननमस्ति तत्र नुदतु। अधुना अधः किञ्चित् नयति चेत् अस्माकं प्राप्यते विकि पुस्तकानि इति। विकि पुस्तकानि पश्यन्तु, वयं किं किं दृष्टवन्तः चेत् सर्वप्रथमं विकिपीडिया, पश्चात् विकिस्रोतः, विकिस्रोते विकिपीडिया मध्ये किं भवति चेत् सामान्यपरिचयात्मकलेखाः भवन्ति। विकिस्रोतसि किं भवति चेत् मूलग्रन्थाः भवन्ति। यदा अभिज्ञानशाकुन्तलम् आवश्यकं चेत् मूलग्रन्थः तत्र प्राप्यते। वेदाः आवश्यकाः, पुराणानि आवश्यकानि, सर्वं तत्र मूलग्रन्थत्वेन प्राप्यते। अधुना ततः परं वयम् अस्माभिः किं दृष्टं, तत्र विकिसूक्तिः इत्यपि दृष्टं। तत्र किं भवति, विकिसूक्ति मध्ये अस्माकं ये प्रसिद्धाः सूक्तयः सन्ति, प्रसिद्धानि वाक्यानि सन्ति, तत्सर्वं तत्र प्राप्यते इति। अतः विकिसूक्ति। पश्चात् अस्माभिः एतत् विकि शब्दकोशः दृष्टः। विक्शनरी इति तस्य अस्ति चेत् विक्शनरी मध्ये कथं चेत् सर्वे शब्दाः ये शब्दकोशे सन्ति ते शब्दाः तत्र प्राप्तुं शक्यन्ते। ततोधिकं किमस्ति, एकत्र एव प्राप्तुं शक्यन्ते। कथं चेत् वयम् अन्वेषणं कुर्मः, पश्चात् अन्ये येषु शब्दकोशेषु सः शब्दः अस्ति चेत् सः प्राप्यते इति। अधुना एतत् सर्वं यदासीत् तत् किम् आसीत्, पूर्वं सर्वैः यत्किमपि कृतमस्ति तत् वयं द्रष्टुं शक्नुमः इति आसीत्, एतावता यत्किमपि अस्माभिः कृतं। परन्तु विकिपुस्तकानि इति चेत् किमस्ति, चिन्तयतु, केनापि टीका कृता अस्ति, केनापि किमपि तस्य कोऽपि मूलग्रन्थः अस्ति, तस्य सन्दर्भे किमपि रिव्यू कृतमस्ति वा किमपि यत्किमपि कृतमस्ति, नूतन रचना कृता अस्ति, तत्सर्वम् अत्र कोऽपि स्थापयितुं शक्नोति। अधुना चिन्तयतु, भवन्तः थीसिस् अपि लिखन्ति खलु, एवं तु विश्वविद्यालयं प्रति दत्त्वा, विश्वविद्यालयाय दत्त्वा किं भवति, तत्र किं शोधगङ्गा इति जालस्थानमस्ति, तत्र उपारोपणं भवति। परन्तु वयं कदा तत्र प्राप्स्यामः, अस्माकं नाम तदा तत्र दृश्यते, परन्तु कियत् बहु अल्प अस्माकं क्रेडिट् भवति तत्र। बहुधा तु किं भवति, तत्र यत् किमपि लिखितमस्ति तत्र बहुधा पश्यन्ति, परन्तु क्रेडिट् रूपेण अस्माभिः यदि अस्माकं थीसिस् इत्यादिकं वा अस्माकं पुस्तकं, बहवः विद्वांसः भवन्ति ये पुस्तकं लिखन्ति, पश्चात् किमस्ति, निःशुल्कतया ते दातुम् इच्छन्ति। अहम् एकस्याः महोदयायाः अत्र उल्लेखं कर्तुम् इच्छामि, यत् सा नवलता भगिनी अस्ति चेत् नवलता भगिनी तत्र किमुच्यते नाम, कानपुरे तस्य अस्ति चेत् तत्र एकस्मिन् महाविद्यालये सा पाठयति। सा बहूनि पुस्तकानि लिखितवती, मेधामन्थः वा अन्यः कोऽपि जीवनपाथेयः इत्यादिकानि पुस्तकानि सा लिखितवती। अधुना सा निःशुल्कतया तत्र यच्छति सर्वेभ्यः। परन्तु किमस्ति, यत् यावत् पर्यन्तं तस्य पार्श्वे मुद्रितपुस्तकानि सन्ति तावत् पर्यन्तं तु सा दातुं शक्नोति। परन्तु पश्चात् किं चेत्, अत्र यदि तत् पुस्तकं स्थापितं, तो विश्वे न तु केवलं तस्याः प्रदेशे, न तु केवलं भारते, सर्वत्र विश्वे अपि तस्याः पुस्तकं प्रदर्शितं भवति। सर्वे तस्य पुस्तकस्य लाभं स्वीकर्तुं शक्नुवन्ति। अतः अत्र तु किमस्ति, अधुना तैः केवलम् एवमेव साहित्यं स्थापितं, परन्तु एतस्य यद् विकि पुस्तकानि इति लिखितमस्ति तत्र वयम् अस्माकं ग्रन्थान् अपि स्थापयितुं शक्नुमः इति अस्ति एषः प्रकल्पः। अतः चिन्तयतु, भवन्तः यत् गृहकार्यमपि कुर्वन्ति चेत् कथं कुर्वन्ति, एकं सन्दर्भं स्वीकुर्वन्ति। चिन्तयतु, अत्र लिखितमस्ति अर्थशास्त्रं चेत् अर्थशास्त्रस्य विषये भवन्तः अन्वेषणं कुर्वन्ति, भवन्तः किमपि पठन्ति, तस्य कोऽपि प्रश्नः अस्ति, तस्य विषये भवान् अन्वेषणं कृत्वा लिखति, सन्दर्भसहितं लिखति चेत् तं
तं लेखं वा तं किम् उच्यते रचनात्मकं कार्यं, तत् रचनात्मकं कार्यं भवन्तः अत्र अपि विकी बुक्स् मध्ये स्थापयितुं शक्नुवन्ति। भवतः सम्पादन अर्थात् भवान् अत्र मुख्य लेखकः भवति। अत्र एवं पूर्वं तु किं भवति, भवान् सम्पादकः भवति। यदा विकिपीडिया मध्ये भवान् किमपि लिखति चेत् विकिपीडिया सम्पादकः भवति, परन्तु अत्र भवन्तः मुख्य लेखकाः भवन्ति। ये स्वस्य रचनात्मकं सर्वं यत्र अत्र स्थापयितुं शक्नुवन्ति। अधुना उपरि विकी बुक्स् इति लिखितमस्ति, तत्र चिह्ने यदि नुदामः विकी बुक्स् इति चिह्नमस्ति, हा अत्रापि किमपि अन्वेषणं करोतु, चिन्ता नास्ति, करोतु। कदाचित् अत्र अहं चिन्तयामि तावत्पर्यन्तं बहु न प्राप्यते, परन्तु न ब्रह्म न आगच्छति अत्र। हा, एषा समस्या अस्ति। हा, सम्पूर्णमेव करणीयं भवति। ह पूर्वं लिखतु, म पश्चात् लिखतु। सूत्राणि न, सूत्रं लिखतु, कदाचित् आगच्छेत्। हाँ, अथातो ब्रह्म जिज्ञासा इति सूत्रस्य, अथातो ब्रह्म जिज्ञासा रामानुजमतेन व्याख्याता। हाँ, पश्यतु अत्र द्वितीयं मध्ये नुदतु एकवारम्। अथातो ब्रह्म जिज्ञासा रामानुजमतेन व्याख्यात। पश्यतु, अहं यद् उक्तवान् तथा कोऽपि कृतवान् अस्ति चेत् अत्र भवन्तः अपि लेखकत्वेन अत्र सर्वं स्थापयितुं शक्नुवन्ति। अतः किञ्चित् नयतु यदि अस्ति चेत्। नास्ति चेत् एवम्। एतत् तु बहु अल्पम् अस्ति, परन्तु बहु किमपि अन्यत् अपि लेखितुं शक्नुमः वयं चेत् अत्रापि अधुना बुक्स् चिह्ने एकवारं नुदतु। तत्र अधः विकिपीडिया इति भवेत्। अधः हाँ, वामतः। अधुना अधः अधः नयतु, जूम् करोतु, सह परियोजनाः लिखितमस्ति तत्र। हाँ, अधुना पश्यन्तु, अस्माभिः सर्वं दृष्टं, केवलम् अन्तिमे यद् विकिमीडिया लिखितमस्ति, मेटा विकी लिखितमस्ति, विकी कॉमन्स् इति लिखितमस्ति, एतत् न दृष्टम्। अधुना केवलम् अधुना कुत्रापि नोदनीयं नास्ति, केवलं शृण्वन्तु। विकिमीडिया इति किमस्ति चेत् एषा संस्था अस्ति या पूर्वं ये प्रकल्पाः मया प्रदर्शिताः ते सर्वे प्रकल्पाः एतस्याः संस्थायाः अन्तर्गतम् आगच्छन्ति। कारणं किम्, एतस्य पृष्ठे यत् किमपि कोडिंग वा किमपि सञ्चालनकार्यं करणीयं भवति, तत् सर्वं कार्यं विकिमीडिया इति काचित् संस्था अस्ति, सा करोति। पश्चात् तस्य पार्श्वे अस्ति मेटा विकी। अत्र किं भवति, एतत् सहायकत्वेन कार्यं करोति। एषापि काचित् भिन्न एषा कश्चन भिन्न प्रकल्पः एव अस्ति, यत्र किमस्ति टेक्निकल कार्यं बहुधा अत्र सर्वं भवति। यदा वयम् अधुना एतस्य फॉर्मेट् पश्यामः चेत् कथं दृश्यते, एतत् सर्वं अत्र सर्वं निर्धारितं स्यात्। तस्य पार्श्वे अस्ति विकी कॉमन्स् इति। अधुना तस्मिन् नुदतु चेत् अस्माभिः किं कृतम्, एकं तु लेखनिर्माणं कृतं, पश्चात् शब्दरचनां शब्दकोश विषये ज्ञातं, पश्चात् ग्रन्थ ये मूलग्रन्थाः सन्ति तस्य अन्वेषणं वा तस्य प्राप्ति कथं चेत् सर्वम् अस्माभिः ज्ञातम्। अधुना मुखपुटम् अत्र यदस्ति विकी कॉमन्स् इत्यस्य, एतस्य विषये अस्माभिः ज्ञातव्यं भवति यत् संस्कृतसम्बद्धं कोऽपि किमपि चित्रं भवन्तः प्राप्नुवन्ति। चिन्तयतु, भवन्तः कुत्रचित् गतवन्तः चेत् तत्र किमस्ति, एकं सम्यक् चित्रं प्राप्तं। तत्र किं करणीयं चेत् यस्य तत् चित्रमस्ति, येन तस्य चित्रस्य निर्माणं कृतं, सः प्रेरणीयः यत् भोः भवतः यत् बहु किमपि सम्यक् कार्यमस्ति, अत्र विकी कॉमन्स् इति कश्चन अस्ति
किमपि जालस्थानमस्ति तत्र स्थापयतु। तेन किमस्ति, न केवलं भवतः परन्तु अन्यस्य कृते अपि एतस्य कार्यस्य किं प्राधान्यम् अर्थात् महत्त्वं भवेत्। अन्यः कोऽपि अपि एतत् कार्यं एतस्य चित्रस्य उपयोगं कर्तुं शक्नुयात्। अधुना सः गूगल् मध्ये स्थापयति चेत् किमस्ति, कापिरैट् आगच्छति, तत्र कोऽपि उपयोगं कर्तुं न शक्नोति। परन्तु अधुना अत्र स्थापितं चेत् अन्यः कोऽपि निःशुल्कतया एतस्य उपयोगं कर्तुं प्रभवति। अधुना अत्र अन्वेषणं कुर्वन्तु संस्कृतमिति। आङ्ग्लभाषायां लिखति चेदपि चलति, संस्कृतेन कदाचित् चलेत्। कारणम् अत्र बहुधा सर्वम् आङ्ग्लभाषायां भवति, परन्तु संस्कृतं लिखति चेत् आगच्छति, चिन्ता नास्ति। संस्कृत इति लिखतु। तर्हि पश्यन्तु अत्र कथम् आगतं चेत् संस्कृतविषये यत् किमपि सम्बद्धमस्ति, अर्थात् संस्कृत आधारीकृत्य यत् किमपि लिखितं तत् सर्वम् अत्र आगतम्। संस्कृत विकिपीडिया कार्यशाला जाताः, पश्चात् संस्कृत विषये यत् किमपि जातं तत् सर्वम् अत्र प्रदर्शयत्। संस्कृत सम्बद्धं यत् किमपि भवति तत् अत्र आगच्छति। अहं चिन्तयामि तावत् पर्यन्तम् अत्र इतः भवन्तः चित्राणि अपि स्वीकर्तुं शक्नुवन्ति निःशुल्कतया। चिन्तयतु, इतः चित्रं स्वीकृतं, भवन्तः मुद्रणं कर्तुमपि इच्छन्ति चेत् कर्तुं शक्नुवन्ति, कोऽपि प्रष्टव्यः न भवति। यदा कथञ्चिदपि मुद्रणं कुर्वन्तु, चिन्ता नास्ति। अधुना एतस्य अपि चिह्ने गच्छामः, विकिमीडिया चिह्ने। चिह्नं प्रति गत्वा अत्र कदाचित् न आगच्छति, तथा उपरि एव गत्वा अस्माभिः किं URL मध्ये essay.wikipedia.org इति लेखनीयं भवेत्। कारणम् इतः पृष्ठे कुत्रापि गन्तुं न शक्नुमः। अथवा बैक् करोतु तावत्। अत्र न केवलं संस्कृतस्य परन्तु याः कापि भाषाः प्रचलन्ति तासां सर्वासां भाषाणाम् अत्र चित्रसङ्ग्रहः अस्ति। अत्र अधुना essay.wikipedia.org मध्ये गत्वा वयं पश्यामः एतस्य उपयोगः कथं भवति। पश्चात् वयं अद्यतनं सत्रं समापयामः। पश्चात् यदि कोऽपि अधिकं ज्ञातुम् इच्छति चेत् वयम् अग्रे चलामः। एकवारं essay.wikipedia.org URL मध्ये लिखतु। चिन्ता नास्ति, एडिट् करो। अधुना अत्र किञ्चित् जूम् करोति चेत् एकम् अधिकम् अहं प्रदर्शयितुम् इच्छामि। भवतु। अधुना अत्र अन्तिमः एषः विषयः, यदि कोऽपि यादृच्छिकपृष्ठम् इति यत् अस्ति तत्र नुदति चेत् अत्र यत् किमपि पृष्ठमस्ति तद् आगच्छति। कदाचित् सः अर्धं पृष्ठमपि स्यात्, कदाचित् सः पूर्णं पृष्ठमपि स्यात्, परन्तु एकं रेण्डम् पेज् इति आगच्छति। तदा कोऽपि एवमेव द्रष्टुम् इच्छति अत्र किं किम् अस्ति चेदपि द्रष्टुं शक्नुवन्ति। पश्चात् तस्य उपरि विषयसर्वस्वं स्वशिक्षा इत्यस्य पूर्वं विषयसर्वस्वम् इति अपि अस्ति चेत् तत्र विषयसर्वस्वे किम् अस्ति, अत्र विकिपीडिया मध्ये यत् किमपि अस्ति,
ये केऽपि लेखाः सन्ति ते सर्वे लेखाः एतस्य वर्गस्य अन्तर्गतम् आगच्छन्ति। पश्चात् एतस्य वर्गस्य उपरि कश्चन वर्गः भवति, तस्य उपरि कश्चन वर्गः भवति, एवम् एवं कृत्वा उपरि गच्छति। परन्तु अन्तिमे सर्वं कुत्र आगच्छति चेत् विषय सर्वस्वम् इत्यत्र। अतः अहं केवलं कोऽपि एवं द्रष्टुम् इच्छति यत् अत्र कथं किं लिखितमस्ति, कुत्र के कीदृशाः विषयाः सन्ति चेत् भवन्तः अत्र गत्वा पश्यन्तु, कर्तुं शक्नुवन्ति। पश्चात् एतत् एरो अस्ति खलु नीलवर्णीयः, तत्रापि नुदति चेत् इतिहासे किमस्ति तदपि अत्रैव द्रष्टुं शक्नुवन्ति भवन्तः। तादृशम् अत्र अस्ति। अतः एकवारं भवन्तः सर्वे एतदपि पश्यन्तु इति मम निवेदनम्। यदि कोऽपि प्रश्नः अस्ति चेत् पृच्छतु कृपया। वयम् अन्तिम पर्याये स्मः। कोऽपि प्रश्नः वा? अहं चिन्तयामि तावत्पर्यन्तम् अत्र सर्वे जानन्ति एतस्मिन् सन्दर्भे। कदाचित् एतत् पुनरावर्तनमेव जातं, परन्तु एतत् प्रारम्भिकेभ्यः एव आसीत्। ये अल्पं जानन्ति ते कथम् एतस्य उपयोगं कर्तुं प्रभवन्ति, एतस्मिन् सन्दर्भे एव एषा कार्यशाला आसीत्। इतोपि यदि कोऽपि प्रश्नः अस्ति चेत् कृपया मां पृच्छन्तु। यदि नास्ति चेत् वयम् एतत् समापयामः। अस्तु, धन्यवादः सर्वेभ्यः। धन्यवादः। धन्यवादः महोदय। धन्यवादः।